ओम नमो भगवते वासुदेवाय। ओम नमो नारायणाय। Namaskar everyone. Today on the occasion of Sri Krishna Janmashtami, I would like to recite few very important shlokas related to Lord Krishna's birth from Srimad Bhagavata Mahapuranam. Shri Shuka Uvacha Atha Sarvagudopetah कालः परमशोभनः यर्ह्येवाजनजन्मर्क्षं शान्तर्क्षग्रहतारकं दिशः प्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठपुरग्रामव्रजाकरा नद्यः प्रसन्नसलिलाह्रदा जलरुहः श्रियः द्विजालिकुलसन्नादस्तबकावनराजयः भवौ वाजस्सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धता मनांस्यासन् प्रसन्नादिसाधूनामसुरद्रुहां जायमाने जने तस्मिन्नेदुर्दुन्दुभयो दिवि जगुः किन्नरगन्धर्वास्तुष्टुवुः सिद्धचारणाः विद्याधर्यश्च ननृतुरप्सरोभिः समन्तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरं निशीथेतमवुद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आवीरासीद्यथा प्राच्यां दिशीन्दुरिव पुष्कलः। श्री गोपाल कृष्ण भगवान की जय। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगम् महार्हवैडूर्यकिरीटकुण्डला तुषापरिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्च्यङ्गदकङ्कणादिभिः विरोचमानं वसुदेव ऐक्षत सविस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतप्माप्लुतो गवाम् अथैनमस्तौ दवधार्य पूरुषं परं नताङ्गः कृतदीः कृताञ्जलिः स्वरोचिषा भारतसूतिकागृहं विरोचयन्तं गतभिः प्रभाववित् तत्सत् श्रीकृष्णदिव्यचरणारविन्दार्पणमस्तु।